ॐ श्रौत्रार्हन्ति चणैरुण्यैर्महर्षिभिर्हरिवन्तो ष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र परस्मैपदप्रकरणम् इत्याख्यम् अवान्तरप्रकरणं गतपाठे सम्पन्नतां गतम्। अस्मिन् अवान्तरप्रकरणे तत्र वयं नपादं न्याङ्यमाङ्य सपरिमुहरुचिनृतिवदबसः इत्यस्य सूत्रस्य आयासयते, परिमोहयते, रोचयते, नर्तयते, वादयते, वासयते इत्यादीनि उदाहरणानि तत्र साधितवन्तः। सर्वेषु लकारेषु च रूपाणि अत्र वयम् उक्तवन्तः। तदनन्तरम् एकं वार्तिकम् अत्र अस्माभिः पठितं। धेट उपसङ्ख्यानं तत्र उदाहृतं धापयेते शिशुमेकं समीची इति तत्र उदाहरणे नाम अस्मिन् वाक्ये धापयेते इति उदाहरणं भवति इति तत्र नाम मन्त्रांशः एव उदाहरणत्वेन अत्र स्वीकृत्य अस्माकं कृते प्रदत्तः ग्रन्थकारेण। ततः अकर्तृभिप्राये तु शेषात् कर्तृपरस्मैपदमित्यनेन परस्मैपदं भवत्येव। अतः परस्मैपदयुक्तानि एतत् सूत्रसम्बद्धानि नाम प्रत्युदाहरणपक्षे एतत् सूत्रसम्बद्धानि च कानिचन उदाहरणानि अत्र दत्तानि। यथा वत्सान् पाययति पयः, दमयन्ति कमनीयतामदं, शिक्षां वासयति वा एवम् एतानि परस्मैपद उदाहरणानि कानिचन दृष्टानि। ततः पूर्वं पठितानि सूत्राणि प्रकरणक्रमानुरोधेन नाम अष्टाध्यायी ग्रन्थे यत् प्रकरणं प्रदत्तं वर्तते तत् प्रकरणक्रमानुरोधेन तत्र पूर्वं पठितानि वाक्यशः इति द्युद्भ्योरुङि इति वृद्भ्यस्य जनोः इति लुटि च क्लुपः इति च यानि सूत्राणि पूर्वं पठितानि तेषां सूत्राणाम् अपि एकमेकम् उदाहरणमत्र उपस्थापितं। लोहितायति लोहितायते इत्यादीनि उदाहरणानि पूर्वं पठितानि एव सन्ति, पुनः अत्र स्मारितानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। नपादम्याङ्यमाङ्य इति परस्मैपदस्य निषेधात् इत्यत आह अकर्तृभिप्राये इति अनन्तरस्येति न्यायेन निगरणचलनार्थेभ्यश्च अणावकर्मकादिति सूत्रद्वयप्राप्तस्य एव नपादम्याङ्यमाङ्य सपरि इति निषेध इति भावः। वाक्यशः इत्यादि प्राग्व्याख्यातमपि सूत्रक्रमेण पुनरुपात्तम् इति एतावान् विशेषः अस्माकं क्रमे गते पाठे प्रवृत्तः। अयं चतुर्थः अन्तिमः च पाठः परस्मैपदप्रकरणस्य अस्माकं क्रमे प्रवृत्तः। अधुना तावत् तिङन्ते अग्रिमं प्रकरणम् अस्माकं क्रमे आरब्धं भवति। अग्रिमं प्रकरणं भावकर्मतिङ्प्रकरणं वर्तते। अस्य प्रकरणस्य प्रथमः पाठः अस्माकं क्रमे अधुना आरब्धो भवति। तत्र मूले कथयति अथ भावकर्मतिङ्प्रकरणम् इति।
व्याख्याता कथयति अथ भावकर्मतिङ् प्रकरणं निरूप्यते। एवं खलु। नाम प्रकृते भावे लकाराः भवन्ति, तस्य लकारस्य लादेशाः तिङः भवन्ति। कर्मणि लकाराः भवन्ति, तेषां लकाराणां स्थाने तिङः प्रत्ययाः भवन्ति इति कृत्वा विशिष्य अपि च तादृशलकारान् आदाय अथवा तादृशलकारसम्बन्धिनः एव प्रकृते प्रत्ययाः अथवा विशेषाः अग्रे वक्ष्यन्ते इति कृत्वा इदं प्रकरणं भावकर्मतिङ् प्रकरणं भवति इति अत्र अस्माभिः अवगन्तव्यम्। व्याख्याता किं कथयति अग्रे इति पश्यामः। लः कर्मणि इति सकर्मकेभ्यः धातुभ्यः कर्मणि कर्तरि च अकर्मकेभ्यः भावे कर्तरि च लकाराः विहिताः। तदिदं सूत्रं तिङन्तप्रकरणस्यास्य आरम्भे अस्माभिः सुष्ठुतया पठितं भवन्तः स्मरेयुः। लः कर्मणि च भावे च अकर्मकेभ्यः, तस्य सूत्रस्य अर्थः अत्र अपेक्षितः। तद्विना अस्य प्रकरणस्य अग्रे पूर्णतया अवगमनं दुष्करम्। अतः तदेव सर्वादौ व्याख्याता स्मारयन् अस्ति। कथयति तेषु कर्तरिलकाराः निरूपिताः। कर्तरिलकाराः सर्वेपि निरूपिताः सन्ति एतावता, कर्तरि एव निरूपिताः एतावता। अथेदानीं भावकर्मणोः लकाराः निरूप्यन्ते। भावे लकाराः भवन्ति, कर्मणि च लकाराः भवन्ति, तेषां निरूपणं क्रियते। निरूप्यन्ते इति प्रतिजानीते। प्रतिजानीते इत्यत्र आत्मनेपदं कथं भवति इति अस्माभिः आत्मनेपदप्रकरणे पठितम्। अर्थः अपि तत्रैव पठितः। कथयति अथ भावकर्मणोर्लडादय इति। मूले उक्तवान् खलु अथ भावकर्मणोर्लडादयः। नाम लट् लिट् लुट् इत्यादयः ये वर्तन्ते लकाराः, ये पठ्यमानाः सन्ति अस्माभिः तिङन्तप्रकरणे, ते इदानीं भावार्थे कर्मार्थे च निरूप्यन्ते इति भावः। कर्तृर्थे तु एतावता पठिताः इति। निरूप्यन्ते इति शेषः। अग्रे कथयति व्याख्याता तत्र शेषात् कर्तरिपरस्मैपदम् अनुपराभ्यां क्रियः इत्यादि परस्मैपदविधिषु प्राप्तेषु आह भावकर्मणोरिति तङिति भावकर्मणोः इति तङ् इदञ्च सूत्रम् आत्मनेपदप्रकरणे अस्माभिः पठितं। सामान्येन तत्र भूयते बभूवे इति एवं रूपाणि अपि दृष्टानि। सम्यक्। अतः पठितं सूत्रम् अपि च तत्र उक्तमपि आसीत् यत् भावव्यवस्था कर्मव्यवस्था च विस्तरेण अस्माभिः अग्रे पठिष्यते इति। सम्यक्। अतः तत्पठितं सूत्रमत्र स्मारितम्। सम्यक्। तर्हि भावकर्मणोः भावे अथवा कर्मणि विहितः यः लकारः, तस्य लस्य स्थाने तङेव भवति। तिङ् तु न भवति। नाम तिप्तस्जि सिप्तस्तम् विभस् मस् एते तु न भवन्ति इति। सम्यक्। एतावत् स्मारयित्वा अग्रे इदानीं सूत्रं पठ्यते, यस्य भावलकारेण कर्मलकारेण च सह सम्बन्धः वर्तते। सूत्रं पूर्वं क्वचित् प्रकरणेषु प्रक्रियाचर्चावेलायां श्रुतम् अस्ति अस्माभिः।
सामान्येन अर्थपरिचयः अपि स्यात्, परन्तु ग्रन्थक्रमानुसारम् अधुना इदं सूत्रं पठ्यमानं वर्तते। सूत्रं भवति सार्वधातुके यक् इति। तार्किकमेव सूत्रमस्ति, नाम तृतीयाध्यायस्थमेव इदं सूत्रं वर्तते। तत्र मङ्गलाचरणे अपि कथयति खलु, प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। उत्तरार्धे तु तृतीयाध्यायस्य एव प्रत्ययानां मुख्यता वर्तते। सम्बद्धोदाहरणसाधनायै अन्यानि सूत्राणि अन्येषु अध्यायेषु यानि सन्ति तानि क्रमानुरोधेन, प्रकरणानुरोधेन, प्रक्रियानुरोधेन वा अत्र आनीयन्ते इति भावः। एवं खलु इति। ततः सूत्रस्य अर्थः ज्ञातव्यः। सूत्रे सार्वधातुके इति सप्तम्यन्तं पदं भवति, यक् इति प्रथमान्तं भवति। तत्र प्रकृतसूत्रे चिण्भावकर्मणोः इति कथयिष्यते, अग्रे व्याख्याता कथयिष्यते। तस्मात् सूत्रात् भावकर्मणोः इति अनुवर्तनं भवति। व्याख्याता कथयति धातोरिति, मूले सूत्रार्थः कृतः खलु, धातोर्यक् प्रत्ययः स्यात् भावकर्मवाचिनि सार्वधातुके परे। सर्वेषु लकारेषु अयं यक् न भवति। तत्र भावे ये लकाराः विहिताः वर्तन्ते, कर्मणि ये लकाराः विहिताः वर्तन्ते, तेष्वपि सार्वधातुकलकाराः ये सन्ति, तेषु सार्वधातुकलकारेषु एव अयं यक् भवति। सार्वधातुके प्रत्यये परत एव अयं यक् भवति इति भावः। लस्य यः सार्वधातुकप्रत्ययः जातः भवति, अथवा विकरणत्वेन वा अथवा लिट् च इत्यादि नैव, सत्यं, विकरणत्वेन वा अथवा प्रकारान्तरेण वा नाम लकारस्य सार्वधातुकत्वं यदि भवति, तादृशसन्दर्भे नाम तादृशसार्वधातुकप्रत्यये परत एव अयं यक् भवति इति भावः। व्याख्याता कथयति धातोरेकाचः इत्यतस्तदनुवृत्तेरिति भावः। नाम धातोः इति अर्थः कुतो लब्धः, धातोरेकाचो हलादेः क्रियासमविहारे यङ् इत्यतः लब्धः इति अर्थः। सम्यक्। अग्रे कथयति भावकर्मवाचिनी इति, चिण्भावकर्मणोः इत्यतस्तदनुवृत्तेरिति भावः इति सूत्रस्य अर्थः। तत्र मित्राणि, भूयते, बभूवे इत्यादीनि भवन्ति लक्ष्याणि। तानि तु लक्ष्याणि अस्माभिः अग्रे पठिष्यन्ते। तेषां विषये नाम भूयते इत्यादीनां रूपाणां सिद्धिः भविष्यति, परन्तु भावकर्म अर्थे, भावकर्मणोः अर्थे लकारः यः विधीयते, तस्य लकारस्य तत्र अन्याः ये व्यवस्थाः सिद्धान्तगताः भवन्ति, ताः व्यवस्थाः अस्माभिः अवगन्तव्याः सन्ति। अतः कतिपये महत्त्वपूर्णाः सिद्धान्ताः, महत्त्वयुक्ताः सिद्धान्ताः भावकर्मणोः अर्थे लकारसम्बद्धाः अस्माभिः अत्र नूनमेव ज्ञातव्याः। तानेव च ग्रन्थकारः अग्रे ज्ञापयितुम् उद्युक्तः वर्तते।
तत्रादौ भावपदार्थविषये चर्चा क्रियते। को नाम भावः? प्रकृते भावशब्देन किं ग्राह्यम्? वयं भावकर्मतिङ्प्रकरणं पठन्तः स्मः। अतः प्रकृते भावपदवाच्यं किम् इति चेत् तत्र आदौ कथयति व्याख्याता, घटस्य भावः घटत्वं तस्य भावस्त्वतलौ इत्यत्रापि अस्माभिः भावपदार्थः चर्चितः खलु। कथयति घटस्य भावः घटत्वम् इत्यादौ प्रकृतिजन्यबोधे प्रकारो भावः। अयं विषयः प्रकृतिजन्यबोधे यः प्रकारः भवति सः भावः भवति इति तस्य भावस्त्वतलौ इत्यादि सूत्रपठनवेलायां मूले व्याख्यायां च सविस्तरम् अस्माभिः चर्चितम्। अग्रे कथयति कवेरयं भावः इत्यादौ अभिप्रायः। कवेरयं भावः इत्यादीनि वाक्यानि यदि यानि वयं कथयामः, तत्र भावः नाम भावशब्दस्य अभिप्रायः इत्यर्थः। अभिप्रायः इति अर्थः भावशब्दस्य भवति इत्यर्थः इति एवम् अस्याः पङ्क्तेः अर्थः अवगन्तव्यः। एवं खलु? यद्यपि पूर्णं वाक्यं नास्ति इदं, परन्तु अध्याहारबलेन वाक्यं पूर्तिं प्रति नेयं। किमुक्तवान्? कवेः अयं भावः इत्यादि। कवेः अयं भावः नाम भावः इत्यादिषु भावशब्दस्य कः अर्थः? अभिप्रायः इति अर्थः ग्राह्यः इति व्याख्यातुः कथनस्य अथवा अस्याः पङ्क्तेः अभिप्रायो भवति इति। समीचीनं। ततः अग्रे कथयति नाम भावशब्दस्य अन्येपि बहवः अर्थाः सन्ति भोः। सर्वात्मना विचारः क्रियमाणः वर्तते। पश्चात् सर्वान्ते वक्ष्यते प्रकृते नाम भावकर्मणोः इत्यत्र भावपदार्थः कः इति पश्चात् वक्ष्यते। कथयति एका कारिका अस्ति, नानार्थरत्नमाला इत्याख्यः कश्चन ग्रन्थः। तद्ग्रन्थस्था एषा कारिका भवति। कथयति भावः पदार्थसत्तायां क्रियाचेष्टात्मयोनिषु विद्वल्लीलास्वभावेषु भूत्यभिप्रायजन्तुषु। भावः पदार्थसत्तार्थे प्रयुज्यते शब्दः भावशब्दः। क्रियार्थे भवति, चेष्टार्थे भवति, आत्मार्थे भवति, योन्यर्थे भवति, विद्वान् इत्येतस्मिन् अर्थे भवति। एवं खलु? भावो विद्वान् इति अमरकोशे एव अस्ति। अपि च किं कथयति लीलार्थे भवति, स्वभावार्थे भवति। भूतिः इत्यपि भाव इत्यस्य अर्थः भवति। अभिप्रायः तदुक्तं खलु, कवेः अयं भावः इत्यादौ अभिप्रायः इत्यर्थः। जन्तुषु जन्त्वर्थे अपि भवति इति कथयति। नाम एवं नानार्थाः नाम विभिन्नाः अर्थाः भावशब्दस्य वर्तन्ते इति भावः। ततः अग्रे कथयति भावः सत्ता स्वभावाभिप्रायचेष्टात्मजन्तुषु इत्यमरः। सत्ता स्वभावः अभिप्रायः चेष्टा जन्तुः इति अर्थः। तत्र अमरकोशे जन्मसु एवं पाठभेदोपि दृश्यते अत्र खलु। जन्मसु इति अर्थात् पाठभेदं पुरस्कृत्य पश्यामः चेत् जन्मार्थे अपि भावशब्दः प्रयुज्यते इति। परन्तु जन्तुषु इति अपि अस्याः अमरपङ्क्तेः अर्थः दृश्यते। जन्तुषु इत्यपि पाठभेदः दृश्यते। जन्मसु इति तु इत्यपि अस्ति एव। इत्यमरः नाम अमरकोशे एवम् अस्ति
एवं भावः। समीचीनम्। एवं भावशब्दस्य बहवो हि अर्थाः वर्तन्ते वाङ्मये। पाणिनीये एव वयं घटस्य भावः घटत्वमिति प्रकृतिजन्यबोधे प्रकारो भावः इति दृष्ट्वा आगतः। पाणिनीये एव पूर्वं तस्य भावस्त्वदलु इत्यत्र। तर्हि तत्र यः उक्तः भावः स एव भावः प्रकृते अपि अस्ति वा इति अधुना द्रष्टव्यं वर्तते। प्रकृते नाम भावकर्मणोः भावकर्मतिङ् प्रकरणे स एव अर्थः अस्ति वा इति द्रष्टव्यं वर्तते। इति चेत् तत् कथयति अग्रे व्याख्याता। इह तु लःकर्मणि इत्यत्र भावशब्दः भावनायां यौगिकः इति आह। नाम लःकर्मणि च भावे च कर्मकेभ्यः इति तत्रापि प्रकृतेपि तदेव गन्तव्यम्। भावशब्दः भावनायां यौगिकः नाम भावनार्थे यौगि भावना का तदपि अग्रे वक्ष्यते। भावनायां यौगिकः वर्तते इत्याह। भावो भावनेति मूले भावो भावना उत्पादना क्रिया। यौगिकः नाम तद् भवति इति भावः। भूशब्दात् तत्र घञ् प्रत्यय भूधातोः घञ् प्रत्ययः वृद्धिः आवादेशः भाव इति शब्दः सिद्धः भवति। कथयति भावो भावना उत्पादिका क्रिया मूले उक्तं खलु। उत्पादना क्रिया इत्युक्तं खलु। व्याख्याता कथयति लःकर्मणि च भावे च कर्मकेभ्यः इति इत्यत्र भावशब्देन भावना विवक्षिते इति भावः। अग्रे भावनाशब्दस्य चिन्तायामपि प्रसिद्धत्वादाह। नाम भावना इति शब्दः चिन्तार्थेऽपि प्रयुज्यते। प्रसिद्धत्वादाह किमाह उत्पादनेति। उत्पादना भावनार्थात् प्रकृते उत्पादना। कोऽर्थः उत्पादना उत्पत्त्यनुकूलो व्यापारः। एवं खलु इत्यस्ति। उत्पत्त्यनुकूलः उत्पत्तिजनकः इति भावः। उत्पत्तिजनकः व्यापारः। व्यापारः क्रियाविशेषः। उत्पादना भवति कथयति। एवञ्च भूधातोः उत्पत्त्यर्थकात् हेतुमण्णौ सम्यक् भू णिच् भू इ वृद्ध्यावादेशयोः भौ इ भावु इ भावि भावि शब्दात् एरचिति भावे अचि भावि अ णिलोपे भाव अ ओ ण्यन्तादिदं साधितमस्ति। सम्यक् सम्यक् तथा न मया यत् पूर्वमुक्तं तथा न। णिलोपे भावशब्दः भावयतेः उत्पत्त्यर्थकात् हेतुमण्यन्तात् नाम भावी एतस्मात् भावी इति ण्यन्तः उत्पत्त्यर्थकः खलु। अतः हेतुमण्यन्तात् स्त्रियामित्यधिकारे ण्या युच् भावशब्दस्य सिद्धिः उक्ता खलु। अधुना भावना इत्येतस्य सिद्धिः उच्यमाना अस्ति। ण्याससन्धो युच् इति युचि अनादेशे टापि भावनाशब्दः इति बोध्यं। सम्यक्। अग्रे कथयति उत्पादना चेयं धात्वर्थान्नातिरिच्यते। नाम धात्वर्थात् भिन्ना नास्ति एषा उत्पादना। उत्पादना भावना नातिरिच्यते नाम धात्वर्थात् न अतिरिच्यते। नाम धात्वर्थात् विभिन्नतां न भजते। अथवा धात्वर्थात् धात्वर्थात् अपेक्षया भिन्नता अस्य नास्ति इति भावः। इति दर्शयितुमाह क्रियेति। मूले उक्तं क्रियेति। व्याख्याते धात्वर्थात्मकक्रियैव उत्पादना इति भाव इत्यर्थः। तर्हि आहत्य किम् अवगतं। धात्वर्थात्मकक्रिया धातोः अर्थः द्वयं खलु। फलं व्यापारश्च। व्यापारः नाम क्रिया। सैव क्रिया उत्पादना इत्युच्यते। उत्पत्त्यनुकूलः व्यापारः इति भावः।
अग्रे कथयति तथा हि फलव्यापारयोर्धातुरिति सिद्धान्तः। अर्थात् धातोः अर्थद्वयं भवति, फलमिति व्यापारश्चेति च। किं कथयति अग्रे? फलव्यापारयोर्धातुरिति सिद्धान्तः। पच धातोः पाकः अर्थः निरूपयति। कथमत्र भावः अवगन्तव्यः। पच धातोः पाकः अर्थः, पाकः विक्लित्यनुकूलव्यापारः, एवं खलु। विक्लित्तिजनकव्यापारविषये विक्लित्तिजनकक्रियाविशेषः वर्तते। कः? पाकः। तत्र विक्लित्त्यंशः फलं, विक्लित्त्यंशः यः भवति सः अंशः फलं भवति, एवं खलु। अधिश्रयणादिस्तदनुकूलो व्यापारः। नाम तदनुकूल तच्छब्देन किं ग्राह्यं? विक्लित्तिः ग्राह्या। विक्लित्त्यनुकूलः व्यापारः अधिश्रयणादिः भवति। सम्यक्। काष्ठसंयोजनं, तण्डुलप्रक्षालनं, जले जलस्थापनं, अग्निशिखा पर्याप्ता अस्ति वा न वा इत्यादिकं सर्वम् अधिश्रयणादि आदिशब्देन ग्राह्यम्। अनुकूलः व्यापारः। कथयति तथाविधव्यापाराश्रयः देवदत्तादिः कर्ता भवति, एवं खलु। व्यापाराश्रयः कर्ता, फलाश्रयः कर्म। कथयति धातुपात्तव्यापाराश्रयः कर्ता इति सिद्धान्तः। इति सिद्धान्तात् नाम वैयाकरणनये तथा सिद्धान्तः वर्तते। फलव्यापारयोर्धातुराश्रयेति स्मृताः फले प्रधानं व्यापारस्तिङर्थस्तु विशेषणम् इति खलु उच्यते भूषणसारादौ। अग्रे कथयति अधिश्रयणादिव्यापारजन्या विक्लित्तिः फलम्। अधिश्रयणादिव्यापारद्वारा जन्यते या विक्लित्तिः सा विक्लित्तिः फलम्, एवं खलु। तत्र मृदुभवनं, मृदुत्वप्रापणं तण्डुलानां सा विक्लित्तिरित्युच्यते खलु। कथयति तदाश्रयत्वात् ओदनं कर्म व्यापारजन्यफलशालिकर्मेति सिद्धान्तात्। व्यापारजन्यफलशालित्वं कर्मणि भवति, व्यापारजन्यफलशाली कर्म भवति इति सिद्धान्तः वर्तते। कथयति एवं सकर्मकेषु सर्वत्र ज्ञेयं। नाम सकर्मकेषु एवं रीत्या सर्वत्रापि ज्ञेयं कर्म किम् इति। भावकर्मणोः इति अस्ति खलु। भावविषये अपि आगमिष्यति। भावादेव यद्यपि चर्चा आरब्धा वर्तते, भावः भावना, उत्पादना, क्रिया इत्युक्तमस्ति। तत्र मध्ये फलमपि बोधितं। फलस्य कर्मणा सम्बन्धः, एवं खलु। व्यापारस्य कर्त्रा सम्बन्धः। व्यापाराश्रय धातोः अर्थद्वयं, व्यापारः फलं, व्यापाराश्रयः कर्ता, फलाश्रयः च कर्म। अग्रे कथयति एधवृद्धौ इत्यस्मिन् अकर्मकेऽपि वृद्ध्यनुकूलव्यापारो धात्वर्थः, एवं खलु। न चैवं सति एधते देवदत्तः इत्यत्र धातुपात्तव्यापाराश्रयत्वात् व्यापारजन्यवृद्धिरूपफलाश्रयत्वात् च कर्तृत्वं कर्मत्वं च स्यादिति वाच्यं। तथा न वक्तव्यम्। अत्रापि कर्मलाभः स्यात्, धातुस्तु अकर्मकः इति न वक्तव्यं। कर्मलाभः कथं स्यात् नाम धातुपात्तः व्यापाराश्रयत्वात्, धातुपात्तव्यापाराश्रयत्वात् व्यापारजन्यवृद्धिरूपफलाश्रयत्वात् च कर्तृत्वं कर्मत्वं च स्यात्। कस्य नाम देवदत्त इत्येतस्य कर्तृत्वं तु अस्ति एव, कर्मत्वमपि स्यात्, अथवा कर्मणः अपि अत्र योग्यतया उपस्थितिः स्यात् इति न वाच्यं। कुतः तद् कथयति धातुपात्तव्यापारजन्यतद्व्यापारव्यधिकरणफलाश्रयत्वं कर्मत्वमिति सिद्धान्तात्।
एवं खलु नाम धातुपात्तव्यापारजन्य तद्व्यापारव्यधिकरणफलाश्रयत्वं नाम तत्र धातुना उपात्तः यः व्यापारः धातुपात्तव्यापारजन्यः तद्व्यापारव्यधिकरणफलाश्रयत्वं कर्मत्वं नाम तत्र व्यधिकरणत्वम् अपेक्षितं समानाधिकरणत्वं नापेक्षितं व्यापाराश्रयः कर्ता एव फलाश्रयः कर्म एव इति सिद्धान्तात् नाम एवं सिद्धान्तः वर्तते व्याकरणनये नाम धातुपात्तव्यापारजन्यं यत् कर्तृत्वं भवति एवं खलु तद्व्यापारव्यधिकरणफलाश्रयत्वं कर्मत्वं भवति नाम कर्तृत्वं कर्मत्वं च अनयोः समानाधिकरण्यं न भवति व्यधिकरणत्वं भवति यतः व्यापारः आश्रयति कर्तारं कर्म आश्रयति फलम् आश्रयति कर्म अतः व्यधिकरणत्वात् प्रकृते कर्मत्वमपि भवति इति न शङ्कनीयं क्व एधते देवदत्त इत्यादिषु इति भावः नाम अत्र विवक्षा एषा वर्तते अत्र कर्मणः उत्पत्तिः भवति इति नास्ति इति भावः अत एव अयं धातुः अकर्मकः अयं धातुः अकर्मकः कथं भवति तत्र इमानि कारणानि उक्तानि सन्ति एते सिद्धान्ताः उच्यमानाः वर्तन्ते अग्रे कथयति एवञ्च फलोत्पत्त्यनुकूलव्यापारात्मिका क्रिया धात्वर्थः इति सिद्धम् एवं खलु फलस्य उत्पत्तेः जनकस्य व्यापारात्मिका या क्रिया वर्तते सा क्रिया धात्वर्थः नाम क्रिया धात्वर्थः भवति इति कथयति एतेन क्रियावाची धातुः धातुवाच्या क्रिया इति अन्योन्याश्रयोऽपि निरस्तः नाम एवं रीत्या लक्षणकरणेन किं लक्षणकरणेन फलोत्पत्त्यनुकूलव्यापारात्मिका क्रिया धात्वर्थः इति कथयति उत्पत्त्यनुकूलव्यापारस्यैव क्रियात्वात् तदुक्तं व्यापारो भावना सैव उत्पादना सैव च क्रिया इति स्पष्टीकरणं कृतम् सम्यक् एवं तर्हि भावः अपि ज्ञातः कर्म किं भवति तत्तु यद्यपि पूर्वं ज्ञातमेव वर्तते तत्र कर्मणः कथं लाभः भवति कर्म कस्य आश्रयः वर्तते इति ज्ञातं कर्ता च कस्य आश्रयः भवति इति ज्ञातं भावः तु नाम कः इति तु ज्ञातमेव अस्माभिः भावः नाम क्रिया इत्येव खलु क्रिया च का कश्चन धात्वर्थः एव कीदृशः धात्वर्थः इति चेत् कीदृशी क्रिया धात्वर्थः इति चेत् फलोत्पत्त्यनुकूलव्यापारात्मिका क्रिया धात्वर्थः भवति इति भावः सम्यक् अग्रे कथयति आम् इदानीम् अग्रे पङ्क्तिः बोधनीया अस्ति ग्रन्थकर्त्रा सा च नाम सा का सा क्रिया सा च धातुत्वेन सकलधातुवाच्या भावार्थकलकारेण अनूद्यते इति वक्तव्यमस्ति परन्तु तदर्थम् अग्रे काचित् अवतरणिका निबध्यमाना वर्तते व्याख्यात्र तां पठामः यथामति अवगन्तुं यत्नं कुर्मः कथयति ननु उत्पत्त्यनुकूलव्यापारस्य एव सर्वत्र धातुवाच्यत्वे सर्वेषां धातूनाम् एकार्थत्वापत्तिः एवं खलु फलोत्पत्त्यनुकूलव्यापारात्मिका क्रियाधात्वर्थः इत्युक्तं खलु तथा यदि उच्येत तदेव कथयति ननु उत्पत्त्यनुकूलव्यापारस्य एव सर्वत्र धातुवाच्यत्वे
नाम धातुवाच्यत्वं यदि स्वीक्रियेत तर्हि सर्वेपि ये केऽपि धातवः सन्ति तेषाम् एकः एव अर्थः स्यात्, एकस्य एव अर्थस्य एकार्थत्वस्य आपत्तिः स्यात्, नाम प्राप्तिः स्यात् इति भावः। एवं खलु। अग्रे कथयति विक्लित्यादि तत्तत् फलोत्पत्त्यनुकूल व्यापारार्थकत्वं तु न सम्भवति। एकैकस्य धातोः विक्लित्यादि तत्तत् फलांशे तदनुकूल व्यापारात्मक व्यापारसामान्य च वाचकत्वानुपपत्तेः इत्यत आह सा च धातुत्वेन सकलधातुवाच्येति। सा क्रिया का क्रिया उत्पादना क्रिया, सा का भावना, भावना का भावः, भावः नाम काचित् क्रिया इति भावः। सा च धातुत्वेन सकलधातुवाच्या। एवं खलु। नाम तत्र यथा उदाहरणाय पच धातुः वर्तते, अग्रे कथयिष्यति, तदेव कथयन्नपि अस्य व्याख्याता। पच्यादयो धातुत्वेन रूपेण, पच्यादय नाम इकानिर्देशः कृतः वर्तते, पच्यादयः, पच्यादयः धातुत्वेन रूपेण उत्पत्त्यनुकूलव्यापारात्मिकां क्रियाम् आहुः। पचित्वादिविशेषरूपेण तु, नाम ते एव धातवः के पच्यादयः पचित्वादिरूपेण, पच्यादिषु पचित्वादिषु च भेदः अस्ति, ईषदिव भेदः अस्ति। पचित्वं तदगतः कश्चन धर्मः, पचित्वादिविशेषरूपेण तु विक्लित्यादि तत्तत् फलांशमाहुः के तेव पच्यादयः पचित्वादिरूपेण। तथा च वाचकतावच्छेदकभेदात् विक्लित्यादिफलविशेषस्य क्रियासामान्यस्य च वाच्यता सङ्गच्छते इति भावः। एतत् सरलतया अहं कथयामि। मम मूले यदुक्तं वर्तते किं, सा च धातुत्वेन सकलधातुवाच्या इति। नाम पचादयः ये धातवः वर्तन्ते ते धातुत्वरूपेण, नाम पच्यादीनां यद् धातुत्वं वर्तते, किं तद् उत्पत्त्यनुकूलव्यापारः, एवं खलु। तादृशी क्रिया एव वस्तुतः सा। अपि च विक्लित्यादिः तत्तत् फलांशः अपि तत्र क्रिया इत्युच्यते। एवञ्च सामान्यार्थे अत्र एकार्थत्वम् अस्ति चेदपि विशेषार्थे भिन्नता भवति इति कथनस्य अभिप्रायः व्याख्यातुः। वस्तुतः मूलं पश्यामः चेत् सा च धातुत्वेन सकलधातुवाच्या, नाम या क्रिया वर्तते सा क्रिया धातुत्वेन सकलधातु, नाम सकलधातूनां वाच्यत्वं भजते इति भावः। नाम सामान्येन क्रिया सर्वेषु अपि धातुषु अस्ति एव खलु, एवं खलु। सामान्येन क्रिया सर्वत्र वर्तते, परन्तु तस्याः क्रियायाः स्वरूपं भिद्यते इति भावः। पठनमपि क्रिया अस्ति, क्रीडनमपि क्रिया अस्ति, भवनमपि क्रिया अस्ति, स्पन्दनमपि क्रिया अस्ति, परन्तु तदगतक्रियात्वभेदः वर्तते। अतः एषा या क्रिया वर्तते सा एषा क्रिया धातुत्वेन सकलधातुवाच्या, परन्तु सकलधातुषु अवतिष्ठते इति भावः। एवं खलु। किञ्चित् एते विचाराः पुनः पुनः चिन्तनेन एव अस्माभिः बुद्धौ स्थापयितुं शक्याः। तथा च भट्टिराः, भट्टिः कथयति,
नाम यत् उक्तं खलु यत् वाचकतावच्छेदकभेदाद् विक्लित्यादिफलविशेषस्य नाम फलविशेषस्य क्रियासामान्यस्य च वाच्यता सङ्गच्छते इति भावः। एवं खलु भावः इत्यनेन इति भावः अर्थात् इति अभिप्रायः। अत्र भावशब्दस्य अभिप्रायार्थः अन्ते पङ्क्तेः अन्ते इति भावः। तथा च भट्टिराः विभज्य सेनां परमार्थकर्म सेनापतिंश्चापि पुरन्दरोऽथ नियोजयामास च शत्रुमध्ये करोतिरर्थेष्विव सर्वधातून्। सर्वधातून् इति अस्ति, धातून् इति नास्ति, धातून्। कथमन्वयः? सेनां परमार्थकर्ता सेनां विभज्य अथ परमार्थकर्ता पुरन्दरः सेनां विभज्य सेनापतीन् च शत्रुसैन्ये नियोजयामास। सः पुरन्दरः परमार्थकर्ता सेनापतिंश्च विभज्य शत्रुसैन्ये नियोजयामास। कथम्? उपमानं दीयते। करोति हि अर्थेषु इव सर्वधातून्। करोतिरर्थेषु इव, करोति हि इति सर्वधातून् अर्थेषु इव, नाम सर्वान् धातून् अर्थेषु यथा, नाम इव यथा करोति हि नियोजयति। करोति नाम क्रिया। सर्वधातून् अर्थेषु नाम विशिष्टेषु अर्थेषु, करोति इति क्रिया, सर्वधातून् योजयति यथा तथा सः परमार्थकर्ता पुरन्दरः सेनां सेनापतिंश्च विभज्य शत्रुसैन्ये नियोजयामास इति भट्टिकाव्ये श्लोकः दृश्यते इति। तर्हि तत्र तु पुरन्दरः शत्रुसैन्ये योजयति सेनांश्च। प्रकृते करोति हि सर्वधातून् अर्थेषु नियोजयति इति भावः। करोति नाम क्रिया, सामान्यतया क्रिया या उच्यते भावः इति। सः सर्वधातून् विशिष्टेषु अर्थेषु नियोजयति इति भावः। नाम एका क्रिया सामान्येन उच्यते या सर्वैः धातुभिः विधीयते, एका विशिष्टा क्रिया। यथा क्रिया तु सर्वत्र वर्तते, परन्तु कीदृशी क्रिया? पठनं वा, लेखनं वा, श्रवणं वा, खादनं वा, पठनं, एवं रीत्या। तद्वत् एषा क्रिया विशिष्टेषु अर्थेषु सर्वधातून् योजयति इति भावः। एतद् सा च धातुत्वेन सकलधातुवाच्या सा क्रिया धातुत्वेन सर्वेषु धातुषु विशेषतया अपि वाच्या भवति इति अभिप्रायम् अवगन्तुम् अहं यत्नं कुर्वन्नस्मि। अत्र भवद्भिरपि अत्र यथामति यत्नः विधेयः। सम्यक्। अग्रे कथयति, अग्रे मूले इतोपि अस्ति खलु भावार्थलकारेण अनूद्यते। एतस्मिन् विषये अपि पठनीयं वर्तते, परन्तु ततः पूर्वं किं कथयन् अस्ति, कांश्चन विषयान् यान् कथयन् अस्ति तान् अपि पश्यामः। किं कथयति? आम्, अस्ति भवति विद्यतीनाम् अपि सत्तानुकूलव्यापारः एव अर्थः। तत्र सत्ता आत्मभरणं तदनुकूलव्यापारस्तु जायते, अस्ति, विपरिणमते, वर्धते, अपक्षीयते, विनश्यति इति
वार्ष्यायणि प्रणीतषड्भावविकारेषु अन्यतमः यथा यथं ज्ञेयः। नाम सत्तानुकूलः व्यापारः यः वर्तते सः व्यापारः एवं रीत्या षड्भावविकारेषु अन्यतमः यथा यथं ज्ञेयः भवति। जायते इत्यपि कश्चन भावः, अस्ति इत्यपि, विपरिणामः अपि, वर्धनमपि, अपक्षयः अपि, विनाशः अपि इति भावः। एते षड्भावविकाराः वाक्यपदीयादिषु ग्रन्थेषु अपि चर्च्यन्ते, भावसम्बद्धाः एव वर्तन्ते इति कृत्वा अत्र उक्तम्। भाष्येपि अस्ति, अतः कथयति भूवादिसूत्रे भाष्ये स्पष्टमेतत्। भूवादिसूत्रे भाष्ये इदं स्पष्टीकृतं वर्तते इति भावः। प्रपञ्चितं च मञ्जूषायामित्यलं, मञ्जूषायामपि प्रपञ्चितं वर्तते इति अलम्। सम्यक्। अग्रे कथयति ननु उत्पादनात्मकक्रियारूपस्य भावस्य, एवं खलु, फलोत्पत्त्यनुकूलव्यापारात्मिका क्रिया, अथवा किमुक्तं मूले भावो भावना उत्पादना क्रिया, एवं खलु। तत्र कथयति उत्पादनात्मकक्रियारूपस्य भावस्य धातुवाच्यत्वे लक्कर्मणि च भावे चाकर्मके वेति भावे कथं लकारविधिः, एवं खलु। अनन्यलभ्यस्यैव शब्दार्थत्वात् इत्यतः। नाम कोऽर्थः, अस्य पूर्वपक्षस्य अर्थः कः? नाम उत्पत्तेः अनुकूलः व्यापारात्मकः यः भावः, यः भावार्थः, सः सर्वेषु धातुषु अस्ति एव खलु। तर्हि लःकर्मणि च भावे चाकर्मकेभ्यः इत्यनेन लकारविधिः कुतः, का वा अपेक्षा? एवं खलु। लःकर्मणि इति भावे कथं लकारविधिः, भावे लकारविधिः कथं भवेत्, किमर्थं भवेत्? अनन्यलभ्यस्य एव शब्दार्थत्वात्, एवं खलु। अनन्यलभ्यः नाम प्रकारान्तरेण लब्धः एव अस्ति खलु भावः, भावार्थः। अतः पुनः तस्मिन्नेव अर्थे लकारविधानस्य किं प्रयोजनम् इतीव अत्र उक्तं वर्तते। विशेषेण समाधानम् उक्त्वापि कदाचित् तस्य पूर्वपक्षस्य अवगमनं पूर्णतया भवेत्। इत्यतः किमः भावार्थलकारेण अनुद्यते इति। अर्थात् तत्र धातौ आदावेव यः भावः विद्यमानः वर्तते, भावार्थः यः विद्यमानः वर्तते, तस्य भावार्थकलकारद्वारा केवलः अनुवादः अत्र क्रियते, पृथक्तया अर्थकथनं नास्ति इति भावः। एवं खलु। नाम धातोः अर्थः भावः अस्ति, तस्मिन् भावे एव अत्र लकारः विधीयते इति उच्यते, तावदेव। पृथक्तया अर्थकथनम् अत्र नास्ति इति भावः। अर्थविधानं लःकर्मणि चाभावे चाकर्मकेभ्यः इत्यत्र नास्ति इति भावः। अतः भावार्थकलकारेण अनुद्यते कः सः भावः, यः धातौ विद्यमानः वर्तते, क्रिया इति यदुक्तम्, एवं खलु। अग्रे कथयति द्वौ त्रयः इत्यादौ द्विवचन बहुवचनवदिति भावः, एवं खलु। द्वौ भवतः तदा द्वयोः विवक्षायां द्विवचनविधानं क्रियते। किमर्थं क्रियते? अग्रे त्रयः इति विवक्षायां बहुवचनविधानं क्रियते। किमर्थं क्रियते? द्वित्वेनैव तत्र द्वयोः अर्थः बहुत्वेनैव बहूनाम् अर्थः जायते खलु। तथा विधानं किमर्थं क्रियते? नाम अनुवादमात्रार्थं, स्पष्टतार्थम् इति भावः, एवं खलु। भावार्थकलकारेण अनुद्यते का सा का धातुत्वेन सकलधातुवाच्या या क्रिया वर्तते,
नाम भावः इत्याख्या या क्रिया वर्तते सा लकारेण भावार्थकलकारेण भावार्थे विहितः यः लकारः तेन सह अनूद्यते तावदेव अनुवादमात्रं तत्र वर्तते पृथक्तया विधानं नास्ति इति भावः सम्यक् इदानीं भावलकारे कः पुरुषः किं वचनम् एते विषयाः अग्रे चर्च्यमानाः वर्तन्ते कथयति युष्मदस्मद्भ्याम् इति मूले पठनीयं युष्मदस्मद्भ्यां सामानाधिकरण्याभावात् प्रथमपुरुषः एवं खलु कथयति युष्मदि अस्मदि च तिङ्सामानाधिकरणे उपपदे मध्यमोत्तमपुरुषौ विहितौ युष्मद्युपपदे सामानाधिकरणे एतत् सर्वम् अस्माभिः पूर्वं पठितमस्ति खलु युष्मदस्मदोः तिङ्सामानाधिकरण्यञ्च तिङ्वाच्यकारकवाचित्वमेव एवं खलु युष्मदस्मदोः सामानाधिकरण्यं किं तिङ्वाच्यत्वं तिङ्वाच्यकारकवाचित्वमेव तिङा वाच्यं यत् कारकं तद्वाचित्वमेव एवं खलु किं युष्मदस्मदोः तिङ्सामानाधिकरण्यं यद् वर्तते तदिदम् अस्माभिः पूर्वं युष्मद्युपपदसमानाधिकरणस्थानिन्यपि मध्यमः इत्यादिषु पठितं कथयति भावे लकारे तु आस्यते त्वया आस्यते मया इत्यादौ भावः एव तिङ्वाच्यः न तु युष्मदस्मदर्थौ तिङा केवलः भाव एव वाच्यः भवति खलु युष्मदस्मद अर्थौ तु तत्र वाच्यौ न भवतः अतो न मध्यमोत्तमौ इत्यर्थः अतः मध्यमपुरुषोऽपि अत्र न भवति भावप्रसङ्गे उत्तमपुरुषोऽपि अत्र न भवति कर्मणि तु भवति अपि च एतदपि अग्रे पठिष्यते अत्र एकवचनमेव भवति प्रथमपुरुषेपि एकवचनमेव भवति द्विवचनं बहुवचनं वा न भवति अग्रे कथयति कर्मलकारे तु त्वं वन्द्यसे अहं वन्द्ये इत्यादौ लकारस्य युष्मदस्मदोश्च सामानाधिकरण्यसम्भवात् पुरुषत्रयमपि यथा यथम् उदाहरिष्यते तदग्रे उदाहरिष्यते कर्मलकारे एवं खलु अग्रे कथयति तिङ्वाच्येति मूले पश्यन्तु तिङ्वाच्यभावनायाः असत्वरूपत्वेन द्वित्वाद्यप्रतीतेः न द्विवचनादि किन्तु एकवचनमेव इति च अग्रे अधुना उच्यमानम् अस्ति व्याख्याता किं कथयति सत्त्वं द्रव्यं सत्त्वं नाम द्रव्यं लिङ्गसङ्ख्यान्वययोग्यं तत्र चादयो सत्त्वे इत्यादिषु अपि सत्त्वशब्दचर्चा अस्मासु प्रवृत्ता खलु अग्रे कथयति बोधयति पङ्क्तेः अर्थं बोधयति तिङ्वाच्या या भावना क्रिया सा असत्त्वरूपा लिङ्गसङ्ख्यान्वय अयोग्या लिङ्गसङ्ख्यान्वया योग्या शब्दशक्तिस्वभावात् शब्दशक्तिस्वाभाव्येन तथा उच्यते प्रतिपाद्यते ततश्च तस्यां तिङ्वाच्यभावनायां द्वित्वबहुत्वयोः अप्रतीतेः युवाभ्यां युष्माभिर्वा आस्यते इत्यादौ न द्विवचनं बहुवचनं च इत्यर्थः नाम युवाभ्याम् आस्येते युवाभ्याम् आस्यन्ते इति न भवति न द्विवचनं बहुवचनं च इत्यर्थः नाम तत्र द्विवचनमपि न भवति बहुवचनमपि न भवति इति भावः अग्रे कथयति तिङ्वाच्ये इत्यनेन कृतवाच्यायाः क्रियायाः लिङ्गसङ्ख्यान्वयित्वात्मकं सत्त्वरूपम् अस्तीत्युक्तं भवति तद्यथा पाकौ पाकाः इत्यादि अत्रापि भावः एव अस्ति परन्तु अत्र द्वित्वं बहुत्वं सर्वं भवति इति भावः तदुक्तं सार्वधातुके यक् इति सूत्रे भाष्ये कृदभिहितो भावो
वत् प्रकाशते इति। द्रव्यवत् लिङ्गसङ्ख्यान् वयं लभते इत्यर्थः। शब्दशक्तिस्वभावात् इति भावः। तद् शब्दशक्तिस्वभावादेव भवति। नाम एतावता किम् आयातं, भावप्रयोगे केवलः प्रथमपुरुषः एव, प्रथमपुरुषेपि केवलम् एकवचनमेव, द्वित्वं नास्ति, बहुत्वं नास्ति। अग्रे ननु तिङ्वाच्यभावनायाः असत्वरूपतया द्विबहुवचनाभावे आस्यतीत्यादौ एकवचनं च न स्यात्। तर्हि एकवचनमपि कथम् इत्यतः आह किन्तु एकवचनमेवेति कथयति। तिङ्वाच्यभावलकारस्येति शेषः। तिङ्वाच्यभावलकारस्य एकवचनत्वं तु भवत्येव इति भावः। अतः तत्र भावः नाम क्रिया, सा तु काचित् एका एव वर्तते, सा एव च अत्र उच्यमाना वर्तते इति कृत्वा एकवचनत्वं तु भवत्येव। एवं खलु। अग्रे कथयति, तस्य औत्सर्गिकत्वेन संख्या अनपेक्षत्वात् अनभिहिते कर्तरि तृतीया। तस्येति कथयति। द्वेकयोर्द्विवचनैकवचने बहुषु बहुवचनमिति सूत्रन्यासं भङ्क्त्वा एकवचनं द्विबहुषु द्विबहुवचने इति सूत्रन्यासः कर्तव्यः। तत्र द्वित्वबहुत्वयोः द्विवचननियमे सति तयोः अविषये एकवचनमिति लभ्यते इति भाष्ये स्पष्टम्। एवञ्च एकवचनस्य एकत्वम् उत्सृज्य द्विबहुवचनान्यविषये विहितत्वेन औत्सर्गिकतया एकत्वसङ्ख्यापेक्षत्वात् भावलकारस्य वाचित्वे अपि एकवचनमेव इति भावः। नाम भाष्यप्रामाण्ययुक्त्या प्रकृते एकवचनत्वं भवत्येव इति प्रतिपाद्यते। एवं खलु। अग्रे कथयति, अनभिहिते इति भावलकारे मूले उक्तं खलु, तस्य औत्सर्गी, तस्य कस्य एकवचनस्य औत्सर्गिकत्वेन संख्यानपेक्षत्वात् अनभिहिते कर्तरि तृतीया इति उच्यते। कथयति, भावलकारे कर्तुः तिङ्वाच्यत्वाभावेन अनभिहितत्वात् तृतीया इत्यर्थः। एवं खलु। केन तृतीया, कर्तृकरणयोस्तृतीया इत्यनेन कर्तृतृतीया एषा। अग्रे उच्यते, त्वया मया अन्यैश्च भूयते इति। त्वया मया अन्यैः, तैः सर्वैः, वृक्षैः, छागैः, वृक्षैः, यत्किमपि वा भवतु, भूयते। कर्तृपदम् एकवचने वा द्विवचने वा बहुवचने कथञ्चिदपि भवितुम् अर्हति, तत्र क्लेशः नास्ति। परन्तु भावे क्रिया अथवा क्रियापदं यद् वर्तते तत्तु एकवचने एव भवति। अग्रे कथयति, त्वत्कर्तृकं मत्कर्तृकम् अन्यकर्तृकं भवनम् इत्यर्थः इति। ततः आम्, इदानीं तत्र लट्लकारस्य प्रथमपुरुषे भू इति धातुः, तत्र च भावकर्मणोः इत्यनेन तङ् भवति, त प्रत्ययः भूत, सार्वधातुके यक् इत्यनेन यक्, भूयत, एत्वं भूयते इत्येव तत्र भवति। अन्यसिद्धान्ताः अत्र द्रष्टव्याः। नाम एकवचनमेव भवति, प्रथमपुरुषः एव भवति, एकवचनमेव भवति, मध्यमपुरुषः उत्तमपुरुषः तु न भवति। प्रतिलकारे रूपाणि भवन्ति, तत्र संशयः नास्ति। सम्यक् इति रूपाणि अत्र ज्ञेयानि। लटि रूपाणि वदामः, भूयते तावदेव, भूयते इति तावदेव, अन्यत् किमपि नास्ति। तेन भूयताभ्यां भूयते, तैः भूयते इति एकविधमेव रूपम् अत्र। एवमेव लिटि अपि एकमेव रूपं, बभूवे, जडस्थझयोरेशिरेचिति सर्वं समर्थव्यं। लिटि अपि एकमेव रूपं भवति। अग्रे अन्ये विशेषाः अत्र सन्ति, तान् विशेषानपि अग्रे अत्र द्रक्ष्यामः। अत्र यद्यपि व्याख्यातुः भाषा कदाचित् क्लिष्टा अनुभूता स्यात्,
तथापि मुख्यतया यः सिद्धान्तः सारतः वा गृहीतः स्यात्, परन्तु अवश्यं ग्राह्यः तदिदमेव, नाम भावः नाम कः इति एकं ग्राह्यम्। अत्र प्रथमपुरुषः एव भवति, तत्रापि एकवचनमेव भवति इति च विशेषेण ग्राह्यं। सम्यक् एतावन्तः विषयाः तु गृह्यन्ते यदि, तर्हि मूले अग्रिमान् विचारान्, अग्रिमानां व्यवस्थानाम् अवगमने साहाय्यं भवति। अस्तु, अग्रे यत् सूत्रं वर्तते तत् सूत्रं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहृदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते भावकर्मतिङ्प्रकरणस्य अस्माकं क्रमे अयं प्रथमः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।